श्रीधरादिनायकं श्रितापवर्गदायकं श्रीगिरीशमित्रमम्बुजेक्षणं विचक्षणं श्रीनिवासमादिदेवमक्षरं परात्परं नागरागिरीश्वरं नमामि वेङ्कटेश्वरं। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। उपेन्द्रमिन्दुशेखरारविन्दजामरेन्द्र बृन्दारकादिसेव्यमान पादपङ्कजद्वयं चन्द्रसूर्यलोचनं महेन्द्रनीलसन्निभं नागरागिरीश्वरं नमामि वेङ्कटेश्वरं। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। नन्दगोपनन्दनं सनन्दनादिवन्दितं कुन्दकुट्मलाग्रदन्तमिन्दिरामनोहरं नन्दकारविन्दशङ्खचक्रशाङ्गसाधनं नागरागिरीश्वरं नमामि वेङ्कटेश्वरं। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। नागराजपालनं भोगिनाथशायिनं नागवैरिगामिनं नगारिशत्रुसूदनं नागभूषणार्चितं सुदर्शनाद्युधायुधं नागरागिरीश्वरं नमामि वेङ्कटेश्वरं। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। तारहीरशारदाभ्रतारकेशकीर्तिसंविहारहारमादिमध्यान्तशून्यमव्ययं तारकासुराटवीकुठारमद्वितीयकं नागरागिरीश्वरं नमामि वेङ्कटेश्वरं। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष माम्। श्रीवेङ्कटेशसहस्रनामस्तोत्रम्। वेङ्कटेशो विरूपाक्षो विश्वेशो विश्वभावनः विश्वसृट्विश्वसंहर्ता विश्वप्राणो विराट्वपुः शेषाद्रिनिलयो शेष भक्तदुःखप्रणाशनः शेषस्तुत्यशेषसायी विशेषज्ञो विभुस्वभूः विष्णुश्च वद्धिष्णु रुत्सहिष्णु सहिष्णुकः
अमरामृत सन्धाता धृत सम्मोहिनी वपुः हरमोहक मायावी रक्षस्सन्दोहभञ्जनः हिरण्याक्ष विदारे च यज्ञो यज्ञविभावनः यज्ञीयोर्वी समुद्धत्ता लीलाक्रोडप्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रक्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः करालवक्त्रः सोमार्क नेत्रषड्गुणवैभवः श्वेतघोणी घोडितभ्रूर्घुर्घुरध्वनिविभ्रमः द्राघेयान्नीलकेशी च जाग्रदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो महोल्काकुलवीक्षणः सटानिर्भिन्नमेघौघोदंष्ट्रारुत्व्याप्तदिक्तटः उच्छ्वासाकृष्णभूतेषु निःश्वासत्यक्तविश्वसृट् अन्तर्भ्रमज्जगद्गर्भोऽनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णु ज्वलन सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभास्तम्भोद्भवो भीम क्षीरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्नकः सिंहमुखो नगः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धसाध्यप्रपूजितः लक्ष्मीनृसिंहो देवेशो ज्वालाजिह्वान्त्रमालिकः खड्गे खेटे महेश्वासी कपाली मुसलिहली पाशी शूली महाबाहो ज्वरघ्नो रोगलुण्ठकः मौञ्जीयुक्छात्रकोदण्डे कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्ठिकः अहीनशयनप्रीतः आदितेयो नघो हरिः संवित्प्रियः सामवेद्यो बलिवेश्म प्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावली विमानितः त्रिपादभूमिस्वीकर्ता विश्वरूपप्रदर्शकः धृतत्रिविक्रमः स्वाङ्घ्रे नखभिन्नाण्डखर्परः पश्चात्वाहिनीधारा पवित्रीतजगत्त्रयः विधिसम्मानितः पुण्यो
दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराधः अगस्त्यमुख्य मुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरश्चाक्षयसायकः खरान्तको दूषणारे स्त्रिरस्करे पूर्वशः ततः शूर्पणखानासां चेत्तावल्कलधारकः जटावान् पर्णशालास्थो मारीचबलमर्दकः पक्षिराट्कृतसंवादो रवितेजा महाबलः शबर्यानीतफलभो हनुमत्परितोषितः सुग्रीवाभयदो दैत्या कायक्षेपणभासुरः सप्ततालसमोच्छेत्ता वालिहृत्कपि संवृतः वायुसूनुकृतासेव त्यक्तपम्पकुशासनः उदन्वत्तिरगशूरो विभीषणवरप्रदः सेतुकृद्दैत्यः प्राप्त लङ्कोलङ्कारवान् स्वयम् अतिकाय शिरश्चेत्था कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशः सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्य स्वामितीर्थनिवासकः लक्ष्मीशरः केळिलोलो लक्ष्मीशो लोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वसुदेव कृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्नीलकुन्तलः पूतना प्राणसंहर्ता तृणावत्ता विनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः गोपिकास्तन्यपायी च बलभद्रानुजोच्युतः वैयाघ्रनखभूषश्च वत्सजित्वत्सवर्धनः क्षीरसारासनरतो दधिभाण्डप्रमर्दनः नवनीतापहर्ता च नीलनीरदभासुरः आभीरतृष्टदौजन्यो नीलपद्मानिभाननः मातृदर्शितविश्वास्य उलूखलनिबन्धनः नलकोबरशापान्तो गोधूलिचुरिताङ्गकः गोसंघरक्षकश्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी दैत्याम्बुदमहानिलः महाजगरचण्डाग्निः शकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः खरजिच्चण्डदीधितिः तालपक्वफलासी च कालीयफणिदर्पः नागपत्नी स्तुते प्रीतः प्रलम्बासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचेलचोरः पाथो लीलाविशारदः वंशगानप्रवीणश्च गोपीहस्ताम्बुजाक्षः
पुरुषोत्तमः अक्रूरस्तुतिसम्प्रीतः कुब्जायौवनदायकः मुष्टिकोरप्रहारी च चाणूरोदरधारणः मल्लयुद्धाग्रगण्यश्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्यः कंसग्रीवाणि कृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमी खलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदोद्धर्ष राजस्मयनिवारणः रुक्मिगर्वापहारी च रुक्मिणीनयनोत्सवः प्रद्युम्नजनकः कामी प्रद्युम्नो द्वारकाधिपः मण्याहर्ता महामायो जाम्बवत्कृतसङ्गरः जाम्बूनदाम्बरधरो गम्यो जाम्बवती विभुः कालिन्दी प्रथिता राम केलिर्गुञ्जावतंसकः मन्दारस्सुमनोभास्वान् सचेशाभीष्टदायकः सत्राजिन्मानसोल्लासे सत्याजाने सुभावः शतधन्वहरसिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राय भ्राता नाज्ञाजिते विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मीप्रणयभाषावान् मित्रविन्दाधिपोभयः स्वमूर्तिकेलिसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरो मृतः भूमिस्तुतो भूरिभोगो भूषणाम्बरसंयुतः बहुरामाकृताह्लादो गन्धमाल्यानुलेपनः नारदादृष्टचरितो देवेशो विश्वराट् गुरुः बाणबाहो विदारश्च तापज्वरविनाशकः उषोद्धर्षयिता व्यक्तः शिववाक्तोष्टमानसः महेशज्वरसंस्तुत्यः शीतज्वरभयान्तकः मृगराजोद्धारकश्च पौण्ड्रकादेवधोद्यतः विविधारिच्छलोद्विग्न ब्राह्मणेषु दयापरः जरासन्धबलद्वेषी केशिदैत्यभयङ्करः चक्रे चैत्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयः वीर्भोक्ता स्निग्धाङ्गशुभलक्षणः धानाभक्षणसम्प्रीतः कुचेलाभीष्टदायकः सत्त्वादिगुणगम्भीरो द्रौपदीमानरक्षकः भीष्मध्येयो भक्तवश्यो भीमपूज्यो दयानिधिः दन्तवक्त्रशिरश्चेत्ता कृष्णासखस्वराट् वैजयन्ती प्रमोदे च बर्हि बर्ह विभूषणः पार्थकौरवसन्धान कारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञ क्रतुहिंसा विनिन्दकः त्रिपुरस्त्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममश्च
शुचिः तप्ता जप्ता क्षमालावान् गन्तानि तालयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टावेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धावान् सत्यधिशुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत् परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेशो मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधीः स्थिरविज्ञानः स्थिरप्रज्ञः स्थिरासनः स्थिरयोगः स्थिराधारः स्थिरमार्गः स्थिरागमः निःश्रेयसो निरीहोऽग्नि निरवत्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो निरसूयकः अनन्तोऽनन्तबाहुरुरनन्ताङ्घ्रिरनन्तदृक् अनन्तवक्त्रोऽनन्ताङ्गो नन्तरूपो ह्यनन्तकृत् ऊर्ध्वरेता ऊर्ध्वलिङ्गो यूध्वमूर्ध्वोध्वशाखकः ऊर्ध्वोध्वाध्वरक्षी च यूध्वज्वालो निराकुलः बीजं बीजप्रदो नित्यो निदानं निष्कृतिकृति महानणीयन् गरिमा सुषमा चित्रमालिकः नभस्सृन्नभसो ज्योतिर्नभस्वान्निर्नभानभः अभुर्विभो प्रभुः शम्भुर्महीयान्भुर्भुवाकृतिः महानन्दो महाशूरो महोराशिर्महोत्सवः महाक्रोधो महाज्वालो महाशान्तो महागुणः सत्यव्रत
जन्यभृज्जन्यसन्नद्धो दिव्यपञ्चायुधो वसि दौर्जन्यभङ्गपज्जन्यः सौजन्यनिलयोलयः जलन्धरान्तको भस्म दैत्यनाशी महामनाः श्रेष्ठस्रविष्ठो द्राघिष्ठो गरिष्ठो गरुडध्वजः ज्येष्ठो दृढिष्ठो वर्षिष्ठो द्राघीयान् प्रणवफणि सम्प्रदायकरस्वामी सुरेशो माधवो मधुः निर्निमेषो विधिर्वेद बलवान् जीवनं बलि स्मत्ता श्रोता विकर्ता च ध्याता नेता समोसमः होता पोता महावक्ता रमता मन्ता खलान्तकः दाता ग्राहयिता माता नियन्तानन्तवैभवः गोप्ता गोपयिता हन्ता धर्मजागरिताधवः कर्ता क्षेत्रकरक्षेत्र प्रदक्षेत्रज्ञात्मवेत् क्षेत्रे क्षेत्रहरक्षेत्र प्रियक्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्तियुन्मुक्तिकस्रग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधनविमानितः रत्नाकरो रत्नरोचि रत्नगर्भाश्रयः शुचिः रत्नसानो निधिर्मौळि रत्नभारत्नकङ्कणः अन्तर्लक्ष्योत्तरभ्यासी चान्तध्येयोजितासनः अन्तरङ्गोदयावांश्च यन्तर्मायो महार्णवः सरसः सिद्धरसिकः सिद्धिः साध्यः सदा गतिः आयुप्रदो महायुष्मानच्चिष्मानोषधीपतिः अष्टश्रीरष्टभागोष्ठककुव्याप्तयशोवृति अष्टापदः सुवर्णाभो यष्टमूर्तिस्त्रिमूर्तिमान् अस्वप्नस्वप्नगस्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्तदुर्निमित्तः शिवङ्करः सुवर्णवर्णसम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरशिवध्यातपदाम्बुजः दाक्षायणीव च स्तुष्टो दुर्वासो दृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्ये विभञ्जनः महाभिचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामः श्रीमन्त्रभावितः हेमाम्बुजसरस्नायी श्रीमनोभाविताकृतिः श्रीपदत्ताम्बुजस्रग्वी श्रीकेळि श्रीनिधिपवः श्रीप्रदो वामनो लक्ष्मी नायकश्च चतुर्भुजः सन्तृप्तस्तर्पितस्तीर्थस्नातृसौख्यप्रदर्शकः अगस्त्यस्तुतिसंहृष्टो दर्शिताव्यक्तभावनः कपिलाचिः कपिलवान् सुस्नाताघविपाटनः वृषा कपिः कपिस्वामी मनोन्तस्थितविग्रहः वह्निप्रियोत्थसम्भाव्यो जनलोकविधायकः वह्निप्रभो
नकुलाभयदो मात्रे सहदेवाभिवन्दितः कृष्णसपथसन्धाता कुन्ती स्तुतिरतोदमी नारदादिमुनिस्तुत्यो नित्यकर्मा परायणः दर्शिताव्यक्तरूपश्च वीणानादप्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नायी सर्वस्वत्यम्बुसेवितः तुम्बुरोदकसंस्पर्श जनचित्ततमोपहः मत्स्यवामनकूर्मादि तीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जामदग्न्यः सरस्तीर्थ जलसेचनतर्पितः पापापहारिकेलाल सुस्नाताघविनाशनः नभो गङ्गाभिषिक्तश्च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेश सुमेखलः वृद्धस्य सुकुमारत्व प्रदः सौन्दर्यवान् सुखे प्रियं वदो महाकुक्षीरिक्ष्वाकुकुलनन्दनः नीलगोक्षीरधाराभूर्वराहाचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयाकराचितः अञ्जनाद्रिनिवासश्च मुञ्जकेशपुरन्दरः किन्नरद्वयसम्बन्धी बन्धमोक्षप्रदायकः वैखानसमखारम्भो वृषज्ञेयो वृषाचलः वृषकाय प्रभेत्ता च क्रीडनाचारसम्भ्रमः संवत्सलेयविन्यस्त राज्यो नारायणप्रियः दुर्मेधो भञ्जक प्राज्ञो ब्रह्मोत्सवमहोत्सुकः भद्रासुरशिरश्छेत्ता भद्रक्षेत्री सुभद्रवान् मृगयाक्षीणसन्नाह शङ्खराजन्यतुष्टिदः स्थाणुस्थो वैनतेयाङ्ग भावितो ह्यशरीरवान् भोगेन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्छटाभास्व विमानान्तस्थितो गुणी विश्वक्सेनकृतस्तोत्रः सनन्दनवरीवृतः जाह्नव्यादीनदेसेव्यः सुरेशाद्यभिवन्दितः सुराङ्गनानृत्यपरो गन्धर्वोत्कायनप्रियः प्राकेन्दुसङ्काशनखः कोमलाङ्घ्री सरोरुहः कच्छपप्रपदकुन्दगुल्फकः स्वच्छकूर्परः मेदुरस्वर्णवस्त्राढ्य कटिदेशस्थमेखलः प्रोल्लसच्छुरिकाभास्वत्कटिदेशशुभङ्करः अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः मन्दारचाम्पेयमालीरत्नाभरणसंभृतः लम्बयज्ञोपवीते च चन्द्रश्रीखण्डलेपवान् वरदो भयदश्चक्रे शङ्खे कौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मीसंश्रितहृत्तटः नीलोत्पलनिभाकार शोणाम्भोजसमाननः कोटिमनोहरो
रक्षकः कामितप्रदः अवस्थात्रयं ताच विश्वतेजस्वरूपवान् ज्ञप्तिज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरातिगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः वेङ्कटाद्रिगदाधर ॐ नम इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतं नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनं श्रवणात् सर्वदोषघ्नं रोगघ्नं मृत्युनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाहि विषविच्छेदि ज्वरापस्मारभञ्जनं विद्याभिलाषी विद्यावान् धनार्थी धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महायशाः पुत्रार्थी सुगुणान् पुत्रान् लभेतायुष्मतस्ततः सङ्ग्रामे शत्रुविजयी सभायां प्रतिवादिजित् दिव्यैर्नामभिरेभिस्तु तुलसीपूजनात् सकृत् वैकुण्ठवासी भगवत्सदृशो विष्णु सन्निधौ कल्हारपूजनान्मासात् द्वितीयः इव यक्षराट् नीलोत्पलार्चनात् सर्व राजपूज्यः सदा भवेत् हृत्संस्थितैर्नामभिस्तु भूयाद्धृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति त्रिसन्ध्यं यो जपेन्नित्यं सम्पूज्य विधिना विभुं त्रिवारं पञ्चवारं वा प्रत्यहं क्रमशोऽयमी मासादलक्ष्मीनाशः स्याद्विमासात् स्यान्नरेन्द्रत त्रिमासान् महदैश्वर्यं ततः सम्भाषणं भवेत् मासं पठन् न्यूनकर्म पूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतस्वस्वं स्वकीयकं चाञ्चल्यचित्तो चाञ्चल्यं मनस्त्वास्थ्यं च गच्छति